हनुमान श्रीपदो वायुपुत्रो रुद्रो नघोजरः अमृत्य वीर वीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणः शूरो वीरो निधिपतिर्मुनिः पिंगाक्षो वरदो वाग्मी सीता शोक विनाशकः शिव शर्वपरो व्यक्तो व्यक्ता व्यक्तो धराधरः पिंगकेश पिंगरोमा श्रुतिगम्य सनातनः अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो राम भक्तः कल्याण प्रकृतिस्थिरः विश्वंभरो विश्वमूर्तिर् विश्वाकारश्च विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः प्लवंगमः कविश्रेष्ठो ज्येष्ठो विद्यावनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सुखो यजः अञ्जनासूनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवस्वर्मर्हलोको जनो लोकस्तपो व्ययः सत्यमोकारगम्यश्च प्रणवो व्यापको मलः शिवो धर्म प्रतिष्ठाता रामेष्ठ फल्गुण प्रियः गोष्पदी कृतवाराशी पूर्ण कामो धरापतिः रक्षोग्न पुण्डरीकाक्ष शरणागत वत्सलः जानकी प्राणदाता च रक्ष प्राणापहारकः पूर्ण सत्व पीतवासा दिवाकर समप्रभः द्रोणहर्ता शक्तिनेता शक्ति राक्षसमारकः रक्षोग्नो रामदूतश्च शाकिनी जीवहारकः भुभुक्कारः तारातिर् गर्व पर्वत वेदनः हेतुर्मान् प्रांशुबीजं च विश्वभर्ता जगद्गुरुः जगत्त्राता जगन्नाथो जगदीशो जनेश्वरः जगत्पिता हरिश्रीशो गरुडस्मय भञ्जनः पार्थध्वजो वायुपुत्रो अमितपुच्छो मितप्रभः ब्रह्मपुच्छ परब्रह्म पुच्छो रामेष्ट एव च सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरंजीवी प्रसन्नश्च सदाशिवः सन्मति सद्गतिर्भुक्ति मुक्तिदः कीर्तिदायकः कीर्ति कीर्तिपदश्चैव समुद्र श्रीपदशिवः उददिक्रमणो देवः संसार भयनाशनः वार्धि बंधन कृद्विश्व जेता विश्व प्रतिष्ठितः लंकारि कालपुरुषो लंकेश गृह भञ्जनः भूता वासो वासुदेवो वसुस्त्री भुवनेश्वरः श्रीरामदूतः कृष्णश्च लंका प्रासाद भञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ता च मूर्तिग्रह ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहत राक्षसः समीर तनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिः जगत्पावनपावनः देवेशोजितरोधश्च रामभक्तिविधायकः ध्याता ध्येयो नभः साक्षी चेतश्चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषण प्रियः शूरो पिप्पलाश्रय सिद्धिदः सुहृत् सिद्धाश्रयः कालः कालभक्षक भर्जितः लंकेश निधनस्थायी लंकादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च
काला गृह प्रलयांतकः कपिलः कपिशः पुण्य राशिर्द्वादश राशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादि निवारकः लक्ष्मण प्राणदाता च सीता जीवन हेतुकः रामधेयो ऋषिकेशो विष्णु भक्तो जटी बली देवारिदर्पहा होता कर्ता हर्ता जगत प्रभुः नगर ग्राम पालश्च शुद्धो बुद्धो निरंतरः निरंजनो निर्विकल्पो गुणातीतो भयंकरः हनुमान्शत दुराराध्यः तपस्साध्यो मरेश्वरः जानकी घन शोकोत्थ तापहर्ता परात्परः वाङ्मयः सदसद्रुपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलंका विदाहकः पुच्छबद्धो यातुधानो यातुधानरिपुप्रियः छायापहारि भूतेशो लोकेशः सद्गतिप्रदः प्लवंगमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकंपि विश्वेश पुरुहूतः पुरंदरः अग्निर्विभावसुर्भास्वान् यमो निरृतिरेव च वरुणो वायुगतिमान् वायुः कौबेरीश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्योशनैश्चरः राहुकेतुर्मरुद्धोता धाता हर्ता समीरजः मशकीकृत देवारिः दैत्यारिर्मधुसूदनः कामः कपि कामपालः कपिलो विश्वजीवनः भागीरथीपदाम्भोजः सेतुबन्ध विशारदः स्वाहा स्वधाः विकव्यम् हव्यकव्य प्रकाशकः स्वप्रकाशो महावीरो लघुश्चामित विक्रमः प्रणिनोडी न गतिमान् सद्गतिस्पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपाप्मा निष्कलङ्कश्च महान् महदहङ्कृतिः खं वायुः पृथिवीयप वह्निर्दिक्काल एव च क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च केचरो भूचरो मनुः हिरण्यगर्भसूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्योगीथश्च वेदवेदाङ्गपारगः प्रतिग्रामस्थितः साध्य स्फूर्तिदाता गुणाकरः नक्षत्रमालिभूतात्मा सुरभिकल्पपादपः चिन्तामणिर्गुणनिधिः प्रजापतिर्नुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मांशार्वरीपतिः किलिकिल्यारवत्रस्त भूतप्रेतपिशाचकः ऋणत्रयः रः सूक्ष्मः स्थूलः सर्वगतः पुमान् अपस्मारः रस्मर्ते श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारः प्रजाद्वारो मोक्षद्वारम् कपीश्वरः नादरूपः परब्रह्म ब्रह्म ब्रह्मा पुरातनः एको नैको जनः शुक्ल स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसत्तमः तमो हर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यशा बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्न्यासो बृहन्नेत्रो बृहद्गलः बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी
ब्रह्मवादी कलाधरः सप्त पाताल गामी च मलयाचल संश्रयः उत्तराशा स्थितः श्रीदो दिव्यौषधवशः खगः शाखा मृगः कपिन्द्रश्च पुराणः श्रुतिसञ्चरः चतुरो ब्राह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः पराजितो जिताराशिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिः कालः परात्परः मनोवेगी सदा योगी संसार भयनाशनः तत्वदाता च तत्वज्ञः तत्त्वं तत्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो युक्ताकारो जयप्रदः प्रलयोमितमायश्च मायातीतो विमत्सरः माया निर्जित रक्षश्च माया निर्मित विश्वपः मायाश्रयश्च निर्लेपो माया निर्वञ्चक सुखः सुखी सुखप्रदो नागो महेश कृत संस्थवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञ सम्मानः तपश्चक्षुश्च भैरवः ग्राणो गन्धस्पर्शनञ्च स्पर्शो हङ्कारमानदः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासः कविरङ्गिराः भृगुर्वसिष्ठश्च वनः तुम्बुरुर्नारदो मलः विश्वक्षेत्रम् विश्वबीजम् विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धि क्षमा तन्द्रा मन्त्रो मन्त्रयुतस्वरः राजेन्द्रो भूपती कण्ठ माली संसार सारथिः नित्य सम्पूर्ण कामश्च भक्त कामधुगुत्तमः गणप केशपो भ्राता पिता माता च मारुतिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात कामजित् कामदहन काम काम्य फलप्रदः मुद्रहारी रक्षोघ्नः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णु भक्तो भयवरप्रदः दर्पः दर्पदो दृप्तः शतमूर्तिः अमूर्तिमान् महानिधिर्महाभोगो महाभोगो महार्थदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोदिलङ्घनः सिंहो नित्यो धर्मप्रमोदनः जितामित्रो जयः सामो विजयो वायुवाहनः जीवदाता सहस्रांशुः मुकुन्दो भूरि दक्षिणः सिद्धार्थ सिद्धिदः सिद्ध सङ्कल्प सिद्धि हेतुकः सप्त पाताल भरणः सप्तर्षिगण वन्दितः सप्ताभिलङ्घनो वीरः सप्त द्वीपोरुमण्डलः सप्ताङ्गराज सुखदः सप्त मात्र निषेवितः सप्त लोकैक मुकुटः सप्त होता स्वराश्रयः सप्त छन्दो निधि सप्त छन्द सप्त जनाश्रयः सप्त सामोपगीतश्च सप्त पाताल संश्रयः मेधा विकीर्तिदः शोक हरिदौर्भाग्यनाशनः सर्ववश्यकरो भर्गो दोषघ्न पुत्र पौत्रदः प्रतिवादी मुखस्तम्भो दुष्टचित्त प्रसादनः पराभिचार शमनो दुःखघ्नो बन्धमोक्षदः नवद्वार पुराधारो नवद्वार निकेतनः नरनारायण स्तुत्यो नरनाथो महेश्वरः
मेखली कवची खड्गी राजिष्णुर्विष्णु सारथि बहुयोजन विस्तीर्ण पुच्छ पुच्छ हतासुरः दुष्ट ग्रह निहंता च पिशाच ग्रह घातुकः बाल ग्रह विनाशी च धर्मो नेता कृपाकरः उग्र कृत्योग्र वेगश्च उग्र नेत्र शतक्रतुः शतमन्यु स्तुतस्तुत्य महातेजो महाबलः समग्र गुणशाली च व्यग्रो रक्षो विनाशकः रक्षोग्नहस्तु ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघशामो परात्मकः समीरतनयो बोधा तत्त्वविद्याविशारदः अमोघो मोघवृद्धिश्च इष्टदोनिष्टनाशकः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थी धन्यसुराराति पुण्डरीकाक्ष आत्मभूः संकर्षणो विशुद्धात्मा विद्याराशि सुरेश्वरः अचलोद्धारको नित्य सेतुकृद्रामसारथिः आनंद परमानंदो मत्स्यकूर्मो निधिशमः वराहो नारसिंहश्च वामनोजमदग्निजः रामकृष्ण शिवो बुद्ध कल्की रामाश्रयो हरः नंदी भृंगी च चंडी च गणेशो गणसेवितः कर्माध्यक्ष सुराध्यक्षो विश्रमो जगतां पतिः जगन्नाथ कपि श्रेष्ठ सर्वावास सदाश्रयः सुग्रीवादिस्तु तत्शान्तः सर्वकर्म प्लवंगमः नखदारित रक्षश्च नखायुध विशारदः कुशल सुधन शेषो वासुकिस्तक्षकस्वरः स्वर्णवर्णो बलाढ्यश्च रामपूज्यो घनाशनः कैवल्यदीप कैवल्यो गरुडपन्नगो गुरुः किल्यारावह ताराति गर्व पर्वत भेदनः वज्रांगो वज्र वेगश्च भक्तो वज्र निवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढ प्रताप सबनो भक्तताप निवारकः शरणं जीवनं भोक्ता नाना चेष्टो यचञ्चलः सुस्वस्थोष्टास्य हा दुःख शमन पवनात्मजः पावन पवन कांतो भक्तागः सहनो बलः मेघनाधरि पुर्मेघ नाद संहृत राक्षसः क्षरो क्षरो विनीतात्मा वानरेश सतांगतिः श्रीकंठ श्रीकंठश्च सहाय सहनायकः अस्थूल स्तननुर्भर्गो देव संसृतिनाशनः अध्यात्म विद्यासारश्च अध्यात्मकुशलः सुधीः अकल्मषः सत्यहेतु सत्यगः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यसत्यपराक्रमः अञ्जना प्राणलिङ्गश्च वायुवंशोद्भवः सुधीः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृत मैनाकवन्दितः सूक्ष्म दर्शनो विजयो जयः क्रान्तदिग्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठ प्रसन्नात्मा ऋस्वनासो मृकोदरः लम्बोष्टकुण्डलीचित्र मालियोगविदाम्बरः विपश्चित्कविरानन्द विग्रहो नन्यशासनः फल्गुनीसूनुरव्यग्रो योगात्मा योगतत्परः योगवेद्यो योगकर्ता योगयो निर्दिगम्बरः अकारादिक्षकारान्त वर्गनिर्मित विग्रहः उलूखलमुख सिंह संस्तुत परमेश्वरः श्लिष्ट जङ्घ श्लिष्ट जानु श्लिष्ट पाणि शिखाधरः सुशर्मामित शर्मा च नारायण परायणः जिष्णुर्भविष्णुरोचिष्णुर्
ग्रसिष्णुस्थाणुरेव च हरिरुद्रानुकृद्वृक्ष कम्पनो भूमिकम्पनः गुणप्रवाह सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत अनाकुलो भवोपायो न पायो वेदपारगः अक्षरपुरुषो लोक नाथो रक्षप्रभुर्दृढः अष्टाङ्गयोगफलभुक सत्यसन्धपुरुष्टतः श्मशानस्थाननिलय प्रेतविद्रावणक्षमः पञ्चाक्षरपरपञ्च मातृकोरञ्जनध्वजः योगिनी वृन्दवन्द्यश्च शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियरिपुर् धृतदण्डो दशात्मकः अप्रपञ्च सदाचार शूरसेनविदारकः वृद्धप्रमोदश्चानन्द सप्तजिह्वापतिर्धरः नवद्वारपुराधार प्रत्यग्रसामगायकः षट्चक्रधामस्वर्लोको भयहृन्मानदो मदः सर्ववश्यकरः शक्तिर् नेता चानन्तमङ्गलः अष्टमूर्तिर्धरो नेता विरूपस्वरसुन्दरः धूमकेतुर्महाकेतु सत्यकेतुर्महारथः नन्दिप्रियस्वतन्त्रश्च मेखली समरप्रियः लोहाङ्गसर्वविद्धन्वि षट्कलशर्वईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञ स्तारकब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान्निर्गलशूली मालिगर्भो निशाचरः रक्ताम्बरधरो रक्तो रक्तमालाविभूषणः वरमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनकविः शाकिनी डाकिनी यक्ष रक्षो भूतौघभञ्जनः सद्यो जातः कामगतिर् ज्ञानमूर्तिर्यशस्करः शम्भुतेजा सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्नवतिमन्त्रज्ञ पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदश्रीमान् अङ्गदप्रिय पीडितः स्मृतिर्बीजम् सुरेशानः संसारभयनाशनः उत्तमश्रीपरिवार श्रीभूदुर्गा च कामदृक् सदा गतिर्मातरिश्वा रामपादाब्ज षट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियसुहृत् रामदूतो लोकबन्धु रन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किम् पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकपरानन्द परेशप्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीता समेत श्रीराम पादसेवाधुरन्धरः इति श्री आञ्जनेयसहस्रनामस्तोत्रम् सम्पूर्णम्।